श्रीनारायणाष्टकं वात्सल्याधभयप्रदानसमयादार्तार्तिनिर्वापणा दौदार्यधगक्षोषणादगणितश्रेयःपदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामेते भवन्नाक्षिणः प्रह्लादास्य विभीषणस्य करिराट् पाञ्चाल्यहल्याध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तमसुरं तत्र विरासीद्दरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादय आत्रत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीं रामात्र विभीषणोय मनघोरक्षोभयादागतः सुग्रीवानयपालयेन मधुना पौलस्त्यमेवागतं युक्त्युक्त्वा भयमस्य सर्वविदितं यो राघवोद्धत्तवा आत्रत्राणपरायणः स भगवान् नारायणो मे गतिः नक्रग्रस्तपदं समुद्धतकरं ब्रह्मादयो भोसुराः पाल्यन्तामिति दिनवाक्यकरिणं देव्येष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहनने चक्रायुधः श्रीधर आत्रत्राणपरायणः स भगवान् नारायणो मे गतिः भो कृष्णाच्युत भो कृपालय हरे भो पाण्डवानां सखे क्वासि क्वासि सुयोधनादपहृतां भो रक्ष मातुरां युक्त्युक्तोक्षयवस्त्रसंभृततनुं यो पालय द्रौपदीमात्रत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापोघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मोचिता आत्रत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं चौतानपादिध्रुवो दृष्ट्वा तस्य मामारुरुक्षुरधृतो मात्रावमानं गतः यं गत्वा शरणं यदा पतपसा हेमाद्रिसिंहासना मात्रत्राणपरायणः स भगवान् नारायणो मे गतिः आर्ता विषण्णाः शिथिलाः भीता घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति।